कुष्माण्डायै नमः। ॐ देवी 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 कुष्माण्डायै नमः। माँ के मंत्र का यह 108 बार का जाप आपके जीवन में अद्भुत चमत्कार लेकर आएगा।